तस्य कुत्र अस्ति क्रमः? तत्र आरम्भं कुर्मः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च श्री गुरुचरणकमलेभ्यो नमो नमः। एतावता किं जातं? काण्डे कुड्ये इत्यत्र प्रातिपदिकत्वम् आपाद्य ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वत्वं स्यात् इति उक्तं। तस्य समाधानं कार्यकालपक्षेण इष्टसिद्धेः इति उक्तं। तत्र एवम् अपि कश्चन प्रकारः भवितुमर्हति। काण्डे इत्यत्र काण्ड इ इति वर्तते, अनन्तरम् एकादेशः जातः। तत्र पूर्वान्तवद्भावेन नाम एकादेशस्य पूर्वस्थानी वर्तते अकारः, तद्घटितः समुदायः अस्ति काण्ड इति समुदायः। तद्वृत्तिः धर्मः प्रातिपदिकत्वरूपः धर्मः। तस्य एकादेश विशिष्टे इत्युक्ते काण्डे इत्यत्र अतिदेशः, काण्डे इत्यत्र अतिदेशः भवति। तर्हि काण्डे इत्यस्य इदानीं प्रातिपदिकत्वं पूर्वं मया किमुक्तं? केवले एकारे अतिदेशः, तथापि वक्तुं शक्यते काण्डे इत्यत्र विशिष्टेऽपि अतिदेशः वक्तुं शक्यते। एकादेशस्य पूर्वस्थानी वर्तते काण्ड इति अकारः, तद्घटितः समुदायः काण्ड इति। तद्वृत्तिः धर्मः प्रातिपदिकत्वरूपः धर्मः। तस्य धर्मस्य एकादेश विशिष्टे इत्युक्ते काण्डे इत्यत्र अतिदेशः। काण्डे इत्यत्र अतिदेशः भवति। इदानीं काण्डे इत्यस्य प्रातिपदिकत्वं पुनः अत्र ह्रस्वत्वापत्तिः पूर्वोक्तरीत्या वर्तते। समाधानं कार्यकालपक्षेण इष्टसिद्धेः इत्यस्य अभिप्रायः परादिवद्भावेन एकारमात्रे प्रत्ययत्वम् आनीयते। काण्डे इत्यत्र एकादेशस्य परस्थानी भवति इकारः, तद्घटितः समुदायः स एव व्यपदेशिवद्भावेन। तद्वृत्तिः धर्मः प्रत्ययत्वं, तस्य प्रत्ययत्वस्य एकारे एकादेश विशिष्टे एकारे अतिदेशः भवति। तर्हि इदानीं काण्डे इत्यत्र एकारे प्रत्ययत्वम् आगतं। दान्तभागः यः वर्तते काण्ड इति, तस्मिन् दान्तभागे एकदेशविकृतम् अनन्यवत् इति न्यायेन प्रकृतित्वम् आनीयते। प्रकृतित्वं नाम प्रत्ययान्त तदादि भिन्नस्य प्रातिपदिकसंज्ञा भवति इति उच्यते खलु। तत्र प्रत्ययान्त तदादि इत्यत्र तत् पदमस्ति खलु। तत् पदेन कस्य ग्रहणं भवति? प्रकृतिरूपस्य। तर्हि तत् पदबोध्यत्वं प्रत्ययान्त तदादि शब्द घटक अथवा तदादि शब्द घटक तत्पदबोध्यत्वं दान्ते एकदेशविकृतम् अनन्यवत् इति न्यायेन आनीयते। तर्हि इदानीं किम् आगतं? प्रत्ययत्वम् आगतं, तदादिपद घटक तत्पदबोध्यत्वं दान्ते आगतं। तर्हि इदानीं प्रत्ययान्त तदादित्वं काण्डे इत्यस्य सिद्ध्यति। अवगतं? प्रत्ययान्त तदादित्वं काण्डे इत्यस्य सिद्ध्यति। काण्डे इत्यस्य इदानीं कार्यकालपक्षे प्रत्ययान्त तदा परादिवद्भावेन एकारे प्रत्ययत्वम् आनीतं, दान्ते एकदेशविकृतम् अनन्यवत् इति न्यायेन तदादिपद घटक तत्पदबोध्यत्वम् आनीतं। तथा च काण्डे इति समुदायस्य इदानीं प्रत्ययान्त तदादित्वं सम्पन्नम्। एवञ्च प्रत्ययान्त तदादित्वमेव आगतं।
प्रत्यान्त तदादि भिन्नमिदं नास्ति इति कृत्वा अस्य प्रातिपदिकसंज्ञायाः वारणं जायते। अवगतम्? तर्हि कार्यकालपक्षेण इष्टसिद्धेः इत्यस्य अयम् अभिप्रायः। अग्रे कस्य क्रमः अस्ति? प्रत्ययभिन्नत्वम् एकारमात्रे यदि अतिदेशः क्रियते चेत् प्रत्ययत्वमादाय प्रत्ययपर्युदासः प्रवर्तते। यदि काण्डे इति विशिष्टे एव अतिदेशः इष्यते इति आग्रहः, तर्हि काण्डे इति विशिष्टे एव अतिदेशः अस्तु, तथापि प्रत्ययान्ततदादित्वम् आगच्छति विशिष्टे। कथं प्रत्ययान्ततदादि? परादिवद्भावेन प्रत्ययत्वमेव आनीयम् एकारे। दान्ते तु प्रकृतित्वम् आनेयम्। तदादिपद घटक तत्पद बोध्यत्वम् इदं दान्ते आनेयम्। इदानीं तदन्त तदादित्वम् आर्थसमाजग्रस्तं भवति। यथा रामौ इत्यत्र रामौ इत्यस्य पदसंज्ञा तथैव भवति। रामौ इत्यस्य सुबन्त तदादित्वं तथैव वर्तते। रामौ इत्यत्र राम औ इत्यवस्थायां वृद्धौ कृतायां रामौ इति एकादेशः भवति, तत्र वृद्धिरूपः। तर्हि एकादेशे कृते सति तत्र औकारे परादिवद्भावेन सुप्त्वं मान्ते एकदेश विकृतम् अनन्यवत् इति न्यायेन तदादिपद घटक तत्पद बोध्यत्वम् एतद् भवति। अनन्तरं सुबन्त तदादित्वं तस्य सम्पद्यते, तथा च पदसंज्ञा। तत्र एकादेशः भवति। एकादेशेन प्रकृतेः कस्यचित् भागस्य विकारः जायते चेत् तत्र अस्माभिः पदत्वम् एवमेव सम्पादनीयम्। तद्वदत्रापि प्रत्ययान्त तदादित्वं सम्पाद्य निषेधः प्रवर्तनीयः। अग्रे बोलिए। एवमेव उच्यताम्। विभक्त्येकादेशो नान्तवत् इति सप्तम्यधिकरणे इत्यादि निर्देशात् तावदेव अस्ति। तर्हि इदानीं कार्यकालपक्षे एकं समाधानम् उक्तम्। यथोद्देशपक्षे किं समाधानं? यथोद्देशपक्षे किं भवति? कार्यकालपक्षे प्रातिपदिकसंज्ञा न स्यात् इति उक्तं। तर्हि किं यथोद्देशपक्षे स्यात् वा? न, यथोद्देशपक्षेपि प्रातिपदिकसंज्ञा न भवति काण्डे इत्यस्य। कुतः न भवति? तर्हि तदर्थम् एकं ज्ञापनं स्वीक्रियते। विभक्त्येकादेशो नान्तवत्। विभक्त्येकादेशः भवति, विभक्तिस्थानिकः एकादेशः यत्र भवति तत्र पूर्वान्तवद्भावः न भवति, अन्तवद्भावः न भवति। अन्तवद्भावेन तत्र प्रातिपदिकत्वम् इत्यादिकं न आनीयते। तत्र निर्देशः ज्ञापकः। कः निर्देशः? कस्य निर्देशस्य ज्ञापकत्वं? तर्हि सप्तम्यधिकरणे च इति निर्देशः। सप्तम्यधिकरणे अधिकरणे इति निर्देशः। निर्देशो नाम शब्दः। भगवता पाणिनिना अधिकरणे इति शब्दः प्रयुक्तः। तत्र अधिकरणे इत्यत्रापि एकादेशः अस्ति। एवमेव एकादेशः अस्ति। काण्डे इत्यत्र यथा एकादेशः तद्वत् अधिकरणे इत्यत्रापि एकादेशः अस्ति। तत्र यदि विभक्त्येकादेशः अन्तवत् स्यात् तथा सति प्रकृतेपि पूर्वान्तवद्भावेन अत्र प्रातिपदिकत्वम् अधिकरणे इत्यस्य स्यात्, तथा सति ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रेण अत्र ह्रस्वत्वं स्यात्। किन्तु तथा न कृतं, तथा निर्देशः न कृतः भगवता पाणिनिना। अतः तेन निर्देशेन किं ज्ञायते? यत् विभक्त्येकादेशः न अन्तवत् इति ज्ञायते। विभक्त्येकादेशः नान्तवत्। एवञ्च विभक्तिस्थानिकस्य एकादेशस्य अन्तवद्भावः न भवति। तर्हि प्रकृतेपि
यथोद्देश पक्षेपि इदानीं यथोद्देश पक्षेपि इदं समाधानं भवितुमर्हति। प्रकृते विभक्ति एकादेशस्य पूर्वान्तवद्भावेन प्रातिपदिकत्वम् आनीयते तच्च नैव संभवति सप्तम्यधिकरणे च इति निर्देशेन विभक्ति एकादेशो नान्तवत् इति ज्ञापनात्। ज्ञापकम् अस्तु। अथवा द्वितीयं समाधानं ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रे प्रातिपदिकग्रहणमेव ज्ञापकम्। कस्मिन् अर्थे? उक्तार्थे। उक्तार्थो नाम विभक्ति एकादेशो नान्तवत् इत्यस्मिन् अर्थे तत्र प्रातिपदिकग्रहणं किमर्थं कृतं? नपुंसके ह्रस्वो नपुंसके इत्येव सूत्रे ताम् नपुंसके अत्र सप्तम्यर्था वृत्तित्वं। वृत्तित्वम् इत्युक्ते विषयत्वं, विषयसप्तमी। विषयतः च अत्र वृत्तित्वरूपा अथवा वाच्यवाचकभावरूपा ग्राह्य, वाचकत्वरूपा। एवञ्च नपुंसके विद्यमानम् इत्यर्थः अस्ति। नपुंसके विद्यमानं किं भवति? तर्हि नपुंसकवृत्तित्वं वाच्यवाचकभावसम्बन्धेन प्रातिपदिके एव वर्तते। नपुंसके किं भवति? नपुंसके लिंगे प्रातिपदिकमेव भवति। धातुः अथवा प्रत्ययः इत्यादिकं न भवति। पदम् इत्युक्ते किं? पदं नाम इदानीं प्रातिपदिकमेव वस्तुतः नपुंसके विद्यमानं भवति। लिंगं कस्य अर्थः? प्रातिपदिकस्य अर्थः। पंचकं प्रातिपदिकार्थः इति उच्यते। स्वार्थं द्रव्यं च लिंगं च संख्याकारकमेव च मनामार्थः केषाञ्चित् त्रयः केषाञ्चित् अग्रिमः। तर्हि इदानीं लिंग नपुंसकवृत्तित्वं नपुंसकलिंगे विद्यमानं किं भवति? प्रातिपदिकं वाच्यवाचकभावसम्बन्धेन। तर्हि नपुंसके इत्युच्यमाने अपि नपुंसके इत्युच्यमाने प्रातिपदिकम् एवं लिंगम् अनयोः। लिंगं नपुंसकम् इति नपुंसकत्वम् अस्ति खलु लिंगं। वाचकं प्रातिपदिकं, वाच्यं लिंगं। वाच्यवाचकसम्बन्धेन नपुंसकवृत्तित्वं प्रातिपदिके अस्ति। अतः नपुंसके इत्युच्यमानेऽपि प्रातिपदिकस्य लाभः सिद्धः। तर्हि प्रातिपदिकग्रहणं किमर्थम्? इदमेव प्रातिपदिकग्रहणम् उक्तार्थे ज्ञापकम् इति उच्यते। वस्तुतः इदं प्रातिपदिकग्रहणम् अन्यार्थमस्ति इति शब्दरत्नग्रन्थे प्रतिपादयिष्यते, किन्तु मूलम् एवं वर्तते। उक्तं यत् उक्तः यः अर्थः विभक्त्येकादेशो नान्तवत् इति यः अर्थः, तस्मिन् अर्थे एतत् प्रातिपदिकग्रहणं ज्ञापकं भवतु। सामान्यापेक्षं ज्ञापकम् नाम विभक्त्येकादेशः न अन्तवत् इति अस्ति खलु। अत्र अस्मिन् अर्थे किं प्रमाणम् इति विचारः प्रवर्तते। सप्तम्यधिकरणे च इति तु उक्तमेव। तर्हि ज्ञाप्रातिपदिकात् इदानीं विभक्त्येकादेशस्य अन्तवद्भावो भवति चेत् को दोषः भवति? अधिकरणे इत्यादि निर्देशानुपपत्तिः भवति। कथम् अनुपपत्तिः भवति? तर्हि तत्र ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रेण ह्रस्वत्वापत्तिः वक्तव्या। ह्रस्वत्वं स्यात् तथा तद् अनुपपन्नं स्यात् इति वक्तव्यम्। तर्हि उच्यते ह्रस्वो नपुंसके प्रातिपदिकस्य विभक्त्येकादेशस्य अन्तवद्भावे ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वत्वापत्तिः उच्यते। तदर्थं सप्तम्यधिकरणे च इति निर्देशः ज्ञापकम् इति उच्यते। तदपेक्षया ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रस्थ प्रातिपदिकग्रहणमेव तस्मिन् अर्थे ज्ञापकमस्तु। नाम व्यर्थं प्रातिपदिकग्रहणं व्यर्थमस्ति। व्यर्थं सत् विभक्त्येकादेशो नान्तवत् इत्यर्थं ज्ञापयिष्यति।
किन्तु वस्तुतः इदं ज्ञापकं न सम्भवति, अस्य ज्ञापकत्वं नास्ति, तादृशार्थज्ञापकत्वं नास्ति। ज्ञापने कृते सत्यपि स्वांशे चारितार्थ्यं न भवति इत्यादि विचारः तत्र टीकाग्रन्थे वर्तते। अयं पक्षः न समीचीनः। सप्तम्यधिकरणे च इत्यस्य ज्ञापकत्वं वक्तुं शक्यते, तत्र क्लेशः नास्ति, किन्तु अस्य ज्ञापक अस्य अन्यार्थत्वम् अस्ति। सत्त्वप्रधान यथा उक्तं गुरुभिः, तत्र आचार्यैः उक्तं खलु, सत्त्वप्रधान प्रातिपदिकग्रहणार्थं प्रातिपदिकग्रहणं वर्तते, तदस्ति सत्त्वप्रधानं वक्ष्यामि। इदानीं मूलम् अवगतं खलु? अग्रे उच्यताम्। इदानीं किमुच्यते? प्रत्ययान्तपर्युदास एव कर्तव्यः। प्रत्ययान्तभिन्नम् इत्येव वक्तव्यं। प्रत्ययभिन्नम् इति मास्तु, प्रत्ययपर्युदासः मास्तु। प्रत्ययः यः केवलः प्रत्ययः अस्ति, प्रत्ययपर्युदासः किमर्थं स्वीक्रियते? केवलस्य प्रत्ययस्य प्रातिपदिकसंज्ञा मा भूत्, एतदर्थं प्रत्ययपर्युदासः स्वीक्रियते खलु। तर्हि उच्यते केवलः यः प्रत्ययः सः अपि व्यपदेशिवद्भावेन प्रत्ययान्तः एव। व्यपदेशिवद्भावेन केवले प्रत्यये प्रत्ययान्तत्वं वक्तुं शक्यते न वा? न शक्यते। अकारः अस्ति, अ इति, केवलः अकारः, तस्य अदन्तत्वम् उच्यते न वा? केवलः यः अकारः सः अदन्तः भवति न वा? भवति खलु? कथं भवति? तद्वत् केवलः प्रत्ययः व्यपदेशिवद्भावेन प्रत्ययान्तः भविष्यति। तत् समाधानमस्ति। तद् तम् अंशम् इदानीम् अप्रकटय्य केवलं केवले प्रत्यये प्रत्ययान्तत्वं व्यपदेशिवद्भावेन अस्ति इति कृत्वा वस्तुतः प्रत्ययान्तत्वमपि आनेतुं न शक्यते। यत्र दोषदानं क्रियते तत्र किमस्ति? हरिषु करुषु इत्यत्र किमुक्तं? प्रत्ययपर्युदासः यदि न स्यात् तर्हि सु सि अनयोः प्रातिपदिकत्वं स्यात् इति उक्तम्। इदानीं किमुच्यते? प्रत्ययपर्युदासः मास्तु, प्रत्ययान्तपर्युदासः एव अस्तु। तर्हि सु सि अनयोः व्यपदेशिवद्भावेन प्रत्ययान्तत्वम् अस्ति। तर्हि व्यपदेशिवद्भावेन प्रत्ययान्तत्वम् अस्ति इति कृत्वा प्रत्ययान्तभिन्नत्वं नास्ति। तर्हि प्रत्ययान्तभिन्नत्वाभावात् अनयोः प्रातिपदिकसंज्ञा नैव स्यात्, तदर्थं प्रत्ययपर्युदासः न करणीयः। अनयोः प्रातिपदिकसंज्ञा वारणार्थं प्रत्ययपर्युदासः न करणीयः। अवगतम्? आवश्यकता का अस्ति इति न पृष्टव्यम्। प्रातिपदिकत्वे जाते किं स्यात्? तत्र सोरुत्पत्तिः स्यात्, अनन्तरं लुक् स्यात्, तस्य अनन्तरं पदत्वं स्यात्। पदत्वे जाते तत्र सातिग्रहणस्य वैयर्थ्यं स्यात् इत्यादिकं भवति। सत्त्वनिषेधार्थं सातिग्रहणं व्यर्थं स्यात्, सर्वं दोषाः सन्ति तत्र। अतः इदानीम् अग्रे उच्यताम्। व्यपदेशिवद्भावेन तस्यापि प्रत्ययान्तत्वात्, एवञ्च प्रत्ययान्तत्वात् प्रत्ययान्तभिन्नं नास्ति तत्र, अतः प्रातिपदिकसंज्ञा न भविष्यति। अस्य च अतथात्वात्, केवलस्य च अतथात्वात् इति अस्ति समाधानग्रन्थः। अस्य कः अभिप्रायः? केवलं प्रत्ययान्तभिन्नम् इति अर्थः नास्ति, अपि तु प्रत्ययान्ततदादिभिन्नम् इत्यर्थः वर्तते। प्रत्ययान्तपर्युदासो नाम प्रत्ययान्ततदादिपर्युदासः। तत्र यस्मात् प्रत्ययग्रहणे यस्मात् स विहितः तदादेश तदन्तस्य च ग्रहणम् इति परिभाषया
तदादि इत्यंशस्य उपस्थितिः भवति कुत्र अर्थवत् सूत्रे। तथा च तदादि विशेष्यक प्रत्यय विशेषणक तदन्त विधिः भवति येन विधिस्तदन्तस्य इत्यर्थः। एवञ्च प्रत्ययान्त तदादि भिन्नम् इति अर्थः अप्रत्ययः इत्यस्य भवति। तर्हि इदानीं व्यपदेशिवत् भावेन केवले प्रत्यये प्रत्ययान्तत्वं कथञ्चित् आनेतुं शक्यते चेत् अपि प्रत्ययान्त तदादित्वम् आनेतुं न शक्यते इति ग्रन्थकर्तुः अभिप्रायः वर्तते। प्रत्ययान्त तदादित्वं नाम प्रत्ययनिष्ठ अन्तावयवता निरूपित प्रकृतिनिष्ठ आद्यवयवता निरूपक समुदायः। प्रत्यय विशिष्टत्वं प्रत्ययान्त तदादित्वं वैशिष्ट्यञ्च स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रय घटितत्व स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रयेतर अघटितत्व किं लिख्यते प्रत्यय विशिष्टत्वं प्रत्ययान्त तदादित्वं स्वनिष्ठ विधेयता निरूपित वैशिष्ट्यञ्च स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रय घटितत्व स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रयेतरा घटितत्वम् एवं स्वघटितत्व। हाँ, एवं स्वघटितत्व स्वघटित तृतीय संबंधः स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रय घटितत्व स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रयेतरा घटितत्व स्वघटितत्व। एतत् तृतीय संबंधेन प्रत्यय विशिष्टत्वं प्रत्ययान्त तदादित्वं यथा पश्यतु राम इति वर्तते प्रातिपदिकं तस्मात् सु इति प्रत्ययः आनीयते चेत् किं भवति स्वं प्रत्यय विशिष्टत्वं प्रत्ययान्त तदादित्वम् इदानीं राम सु इत्यस्यैव। कथं तर्हि स्वपदेन प्रत्ययः प्रत्ययनिष्ठ विधेयता निरूपित उद्देश्यताश्रयः भवति राम प्रातिपदिकं यद् वर्तते प्रकृतिः तद्घटितत्वं रामसु इत्यत्र वर्तते। एवं प्रत्ययनिष्ठ विधेयता निरूपित उद्देश्यताश्रयः राम इति तदितरः घटपटादिकं तत् अघटितत्वं रामसु इत्यत्र अस्ति। एवं स्वघटितत्वं स्वपदेन प्रत्ययः स्वघटितत्वमपि रामसु इत्यत्र अस्ति। एवं रीत्या एतत् सम्बन्धत्रयेण प्रत्यय विशिष्टं किं जातं रामसु इति समुदायः प्रत्यय विशिष्टः जातः। अयमेव समुदायः प्रत्ययान्त तदादि इति उच्यते। स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रय घटितत्व स्वपदेन प्रत्ययः विधेयता प्रत्यय प्रत्ययनिष्ठा या विधेयता तन्निरूपित उद्देश्यता कुत्र अस्ति राम इत्यत्र। राम इति शब्दम् उद्दिश्य खलु सुप्रत्ययः आगतः प्रातिपदिकात् खलु प्रत्ययः सुप्रत्ययः भवति अन्य शब्द घटपटादि तद् अघटितत्वम् अपि अत्र अस्ति। एवं स्वघटितत्वमपि अस्ति प्रत्ययघटितत्वम्। तत्र इतोपि योजना कर्तुं शक्यते परिष्कारस्य तत्र स्वनिष्ठ चर्मावयवता निरूपकत्व स्वनिष्ठ विविधाः प्रकाराः भवितुमर्हन्ति। स्वनिष्ठ विधेयता निरूपित उद्देश्यताश्रय निष्ठाद्यवयवता निरूपकत्व स्वनिष्ठ
विधेयता निरूपित उद्देश्य आश्रयेतर निष्ठाद्य इतरेतर निष्ठाद्यवयवता अनिरूपकत्व अथवा इतर निष्ठाद्यवयवता अनिरूपकत्व इत्यादि रीत्या परिष्कारस्य प्रकाराः भवितुमर्हति। तात्पर्यं किम्? प्रकृति प्रत्यय अनयोः यः समुदायः तत्रैव प्रत्ययान्त तदादित्वं तत्र तिष्ठति। अयं धर्मः तत्रैव समुदाये तिष्ठति। एतादृश धर्मः व्यपदेशिवद्भावेन केवले प्रत्यये आनेतुं न शक्यते। कुतः न शक्यते? यतोहि अयं धर्मः अशास्त्रीयः धर्मः, शास्त्रीयः धर्मः नास्ति इति ग्रन्थकारस्य अभिप्रायः। प्रत्ययान्त तदादित्वम् इति धर्मः शास्त्रीय धर्मो नास्ति। शास्त्रकारीय संकेततावच्छेदकः अथवा संकेत विषयतावच्छेदकः धर्मः अयं नास्ति। न हि शास्त्रकारैः तदादि इति पदस्य संकेतः कुत्रचित् सूत्रेण क्रियते। नाम तस्य यथा प्रातिपदिकम् इति किं भवति, संज्ञा अस्ति खलु, तस्य तु अर्थवद धातुरीत्या इति सूत्रेण संज्ञा क्रियते, संकेतः क्रियते। किन्तु तदादि इति शब्दस्य संकेतः नास्ति, इत्युक्ते तत्र तत् संज्ञाबोधकं नास्ति, तत् शक्तिग्राहकं किमपि सूत्रं नास्ति। तदादित्वम् आम् परिभाषया आगच्छति। अतः शास्त्रकारीय संकेत विषयतावच्छेदक धर्मः अयं नास्ति इति कृत्वा अयं धर्मः अशास्त्रीय धर्मः। व्यपदेशिवद्भावेन च अशास्त्रीयस्य धर्मस्य आनयनं न भवति इति कृत्वा प्रकृते प्रत्ययान्त तदादित्वं व्यपदेशिवद्भावेन केवले प्रत्यये वक्तुं न शक्यते। न भवति। कस्यचित् इत्युक्ते अस्ति, अस्ति, तथा नियमः अस्ति। व्यपदेशिवदेकस्मिन् इति एकं शास्त्रं, शास्त्रं नाम सूत्रमस्ति। सूत्रेण कस्य धर्मस्य अतिदेशः भवति? तर्हि शास्त्रीयस्यैव धर्मस्य अतिदेशः भवति। शास्त्रे अतिदेशविधायकं यत् सूत्रमस्ति तेन कस्य धर्मस्य अतिदेशः स्यात्? तर्हि प्रत्यासत्या शास्त्रीय धर्मस्यैव अतिदेशः। यस्य कस्यापि धर्मस्य अस्माभिः अतिदेशः कर्तुं न शक्यते। बहुविधाः धर्माः शब्दे भवन्ति। किं सर्वेषां धर्माणाम् अतिदेशः क्रियते वा? सूत्रेण शास्त्रेण क्रियते। व्यपदेशिवदेकस्मिन् आद्यन्तवदेकस्मिन् इति अस्ति। आद्यन्तवदेकस्मिन् इति सूत्रमस्ति तेन, अथवा व्यपदेशिवदेकस्मिन् इति परिभाषा वर्तते। अनेनैव अतिदेशः क्रियते। शास्त्रेण यदा अतिदेशः कर्तव्यः तर्हि प्रत्यासत्या शास्त्रीय धर्मस्यैव अतिदेशः शास्त्रेण क्रियते। यस्य कस्यचित् धर्मस्य अतिदेशः शास्त्रेण न क्रियते। प्रत्यासत्या नाम तत्र नाम शास्त्रेण क्रियते खलु। प्रत्यासत्ति इत्युक्ते संबन्धः। शास्त्रेण यस्य संबन्धः भवति यस्य धर्मस्य, तस्यैव धर्मस्य शास्त्रेण अतिदेशः भवति। यस्य कस्यचित् धर्मस्य अतिदेशः, इदानीं कश्चन शब्दः भवद्भिः उच्चरितः, तर्हि भवदुच्चरितत्वरूपः धर्मः तस्मिन् शब्दे भवति। तस्य धर्मस्य शास्त्रेण अतिदेशः न क्रियते। सः न शास्त्रीयः धर्मः, अशास्त्रीयः धर्मः। नाम शास्त्रेण यदा कस्यचित् धर्मस्य अतिदेशः क्रियते चेत् तर्हि कस्य धर्मस्य क्रियते? शास्त्रीयस्यैव इति प्रत्यासक्ति इत्युक्ते तत् सम्बद्धत्वं। शास्त्रसम्बद्धस्यैव धर्मस्य असम्बद्धस्य न क्रियते इति अभिप्रायः। प्रत्यासक्ति न्याय प्रत्यासक्ति तावदेव। प्रत्यासक्ति नाम सम्बन्धः।
भवद्भिः न्यायः पठितः वा? सामान्यलक्षणा प्रत्यासक्तिः, ज्ञानलक्षणा प्रत्यासक्तिः इत्यादि पदानि तत्र आगच्छन्ति। सामान्यलक्षणा प्रत्यासक्तिः, ज्ञानलक्षणा सन्निकर्षः, सम्बन्धः, तस्य अभिप्रायः, प्रत्यासक्तिः इत्यस्य सम्बन्धः। तर्हि इदानीं किं जातं? तर्हि प्रत्ययान्त तदादित्वम् अतिदेष्टुं न शक्यते, तस्मात् प्रत्ययान्त तदादि भिन्नमेव इदं भवति। अतः केवलः प्रत्ययान्त तदादि भिन्नः एव भवति, तस्मात् तस्य प्रातिपदिकसंज्ञा स्यात्। अतः तद्वारणार्थं प्रत्ययपर्युदासः कर्तव्यः एव। हाँ, केवलस्य च अतथात्वात्, केवलस्य च अतथात्वात् इति केवलस्य प्रत्ययान्त तदादित्वं न वक्तुं शक्यते। केवलस्य प्रत्ययस्य प्रत्ययान्त तदादित्वं वक्तुं न शक्यते। अवगतं वा? अन्यथा त्वदुक्तरीत्या भवदुक्त यत्तु कारैः उक्तरीत्या किमस्ति? सुप्तिङोरपि तदन्तत्वात् पदत्वं स्यात्। सुप्तिङोः अत्रैव हरिषु करोषि इत्यत्र केवलं यः सुप् वर्तते, सुप् हरिषु इत्यत्र सुप्, तस्यापि प्रत्ययान्तत्व सुबन्तत्वं भवदुक्तरीत्या सुबन्ततदादित्वम् अस्ति तत्र। व्यपदेशिवद्भावेन सुबन्ततदादित्वम् अस्ति इति कृत्वा तस्य पदत्वं स्यात्। केवलस्य सु इत्यस्य हरिषु घटक सु इत्यत्र केवले सु इत्यत्र सुबन्त भवदुक्तरीत्या एकस्मिन् प्रत्यये तत्र प्रत्ययान्त तदादित्वं वर्तते। तर्हि अत्रापि व्यपदेशिवद्भावेन सुबन्त तदादित्वं वक्तुं शक्यते सु इत्यत्र। तर्हि तस्य पदत्वं स्यात्। सुबन्त तदादेः पदसंज्ञा खलु। हरिषु इत्यत्र षु इति वर्तते खलु, तस्मिन् षु इत्यत्र सुप्त्वमस्ति न वा? व्यपदेशिवद्भावेन तत्रैव सुबन्त तदादित्वं भवदुक्तरीत्या स्यात्। यथा भवद्भिः हरिषु करोषि इत्यत्र षु इत्यत्र प्रत्ययान्त तदादित्वम् उच्यते अथवा प्रत्ययान्तत्वम् उच्यते, तद्वत् हरिषु इत्यत्र सु इत्यत्र हरिषु घटक सु इत्यत्र सुबन्त तदादित्वमपि स्यात्। व्यपदेशिवद्भावेन स्यात् चेत् किं स्यात्? तस्य पदत्व सुबन्त तदादेः पदसंज्ञा भवति। पदसंज्ञा प्रातिपदिक संज्ञा न। पदसंज्ञा कस्य भवति? नाम सुबन्तस्य अथवा सुबन्त तदादेः तिङन्त तदादेः पदसंज्ञा। तर्हि इदानीं हरिषु घटक सु इत्यस्य व्यपदेशिवद्भावेन सुबन्त तदादित्वात् तस्य पदत्वं स्यात्। पदत्वे सति सकारस्य षत्वनिषेधः स्यात्। सात्पदाद्यो इति पदादि इत्यनेनैव षत्वनिषेधः स्यात्। तथा च सातिग्रहणं व्यर्थं स्यात्। सातिग्रहणं तत्र व्यर्थमेव स्यात्। हाँ, अग्रे सात्पदाद्योः इति निषेधः स्यात् षत्वस्य। हाँ, उच्यते। तत्त्वं कर्तव्यं न। साद्ग्रहणं व्यर्थम् इति न, पदादित्वात् तस्य निषेधः स्यात्। साद्ग्रहणं व्यर्थम् इति मया उक्तं, किन्तु अत्र तथा न। पदत्वं स्यात्, तर्हि पदादेः सस्य पदादेः सस्य षत्वनिषेधः स्यात्। हाँ, अत्र अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रे अधातुः अप्रत्ययः इति समस्तपदद्वयं वर्तते।
तदपेक्षया धातुश्च प्रत्ययश्च इति धातु प्रत्ययौ न धातु प्रत्ययौ अधातु प्रत्यय इत्यपि वक्तुं शक्यते। तत्र द्वन्द्वे कृते सति द्वन्द्व समीपे उच्चरितस्य नयः प्रत्येकम् अभिसम्बन्धे अधातुः अप्रत्ययः इति अर्थस्थ एव भवति। तर्हि किमर्थं तथा अनुक्त्वा अधातुः अप्रत्ययः इति पृथक् पृथक् किमर्थम् उक्तम् इति चेत् तत्र किमपि प्रयोजनं नास्ति तस्य पृथक् पृथक् कथनस्य स्पष्टप्रतिपत्तिः। तत्रापि तन्त्रेण उच्चारणम् एकशेषादिकं सर्वं स्वीकरिष्यते पूर्ववत् पूर्ववत् सर्वं स्वीकृत्य तथा अर्थः वर्णयिष्यते। किन्तु अत्र किमर्थं तथा नयद्वयोपादानं किमर्थं स्पष्टप्रतिपत्त्यर्थं तावदेव। हाँ माइक कुत्र गतं भो? माइक कार्यं न करोति किम्? अस्तु महासंज्ञाकरणं किमर्थं? प्रातिपदिकम् इति एतावती महती संज्ञा क्रियते। ति घु घ एवमेव कर्तव्यं खलु। संज्ञा नाम यथो न लघीयः इति भाष्यमस्ति। तर्हि महती संज्ञा क्रियते किमर्थं? प्रातिपदिकम् इति महती संज्ञा क्रियते। तत्र किं बीजं किं कारणं? तर्हि उच्यते श्रुत्यनुरोधात्। श्रुतौ अपि इयं संज्ञा नाम प्रातिपदिकशब्देन व्यवहारः वर्तते। प्रातिपदिकशब्दस्य प्रयोगः अस्ति अथर्वण श्रुतौ। अथर्ववेदे पठतु तत्र किं लिखितमग्रे? महासंज्ञाकरणं श्रुत्यनुरोधात्। हाँ तथा च अथर्वणे पठ्यते। अथर्वणश्रुतिः वेदः अस्ति तत्र पठ्यते। को धातुः कः प्रत्ययः किं प्रातिपदिकम्? प्रातिपदिकम् श्रुतौ तस्य शब्दस्य उपादानमस्ति। अतः श्रुतिप्रसिद्धत्वात् श्रुतौ प्रसिद्धिः अस्ति इति कृत्वा सा एव संज्ञा अत्रापि क्रियते। प्रातिपदिकम् इति महती संज्ञा। महती संज्ञा अन्वर्थः भवत्येव। अन्वर्थत्वम् अस्यापि अस्ति। अस्तु किम् अभ्युत्पन्नानि इह उदाहरणानि। दित्थादीनि अभ्युत्पन्नानि इह उदाहरणानि। अत्र अस्य सूत्रस्य उदाहरणं किम् चेत् दित्थादिशब्दः। दित्था काष्ठमयो हस्ति इति उच्यते। दित्था दवित्थः इत्यादि शब्दाः सन्ति। तत्र अभ्युत्पन्नाः। अभ्युत्पन्नाः इत्युक्ते प्रकृतिप्रत्यय विभाग शून्याः। तत्र प्रकृतिप्रत्यय विभाग ज्ञानपूर्वकं तत्र शास्त्रस्य प्रवृत्तिः न भवति। अभ्युत्पन्नाः प्रकृति प्रत्यय विभाग शून्याः सन्ति। का प्रकृतिः कः प्रत्ययः इत्यादिकं तत्र किमपि नास्ति, विभागः नास्ति। तादृशम् अस्य सूत्रस्य उदाहरणं भवति। धातु भिन्नत्वं तत्र अस्ति, प्रत्यय भिन्नत्वं, प्रत्ययान्तदादि भिन्नत्वं, अर्थवत्वं सर्वमस्ति। अतः अस्य सूत्रस्य दित्थादीनि अभ्युत्पन्नानि इह उदाहरणानि। इति प्राञ्चः अभ्युत्पत्तिपक्षस्य तत्र प्रातिपदिकानि अभ्युत्पन्नानि भवन्ति इति एकः पक्षः। तस्य इदमेव ज्ञापकम्, इदं सूत्रं ज्ञापकं भवति। कथं ज्ञापकं? तत्र
यत्र अव्युत्पत्ति पक्षे किं भवति प्रकृति प्रत्यय विभाग ज्ञानं नास्ति तर्हि तत्रैव प्रत्यय भिन्नं प्रत्ययान्त भिन्नं धातु भिन्नं एतत् सर्वं तत्रैव सम्भवति अतः अव्युत्पत्ति पक्षस्य इदमेव सूत्रं ज्ञापकम् अस्ति प्रातिपदिकानि अभ्युत्पन्नानि अपि भवन्ति गुणादयो अभ्युत्पन्नानि प्रातिपदिकानि इति अस्ति तत्र तथैव कानिचन प्रातिपदिकानि अभ्युत्पन्नानि भवन्ति इत्यत्र इदं सूत्रं प्रमाणं भवति इति प्राचीनाः आचार्याः वदन्ति वस्तुतः अत्र व्युत्पत्तिपक्षेपि अस्य सूत्रस्य उदाहरणम् अग्रे ग्रन्थकृता वक्ष्यते ज्ञापनं नाम इदानीं तादृशं शब्दस्वरूपं सर्वं नाम धातुजमाः इति अस्ति नाम यत्किमपि यः कोऽपि शब्दः भवति चेत् तस्य शब्दस्य धातुना निष्पत्तिः भवति तत्र कश्चन धातुः भवति तस्मात् कश्चित् प्रत्ययः क्रियते तत् प्रकृतिः भवति प्रत्ययः भवति इति व्युत्पत्तिपक्षे सर्वत्र यः कोऽपि धातुः भवति यः कश्चित् प्रत्ययः भवति तत्र एवं सति तादृशानां शब्दानां प्रत्ययान्त तदादि भिन्नत्वं न संभवति तर्हि प्रत्ययान्त तदादि भिन्नः कः शब्दः भवेत् यदि सर्वेपि व्युत्पन्नाः शब्दाः तर्हि कः शब्दः प्रत्ययान्त तदादि भिन्नः भवेत् अस्तु प्रत्यय भिन्नः भवति धातु भिन्नः अपि भवति किन्तु प्रत्ययान्त तदादि भिन्नः कः शब्दः कोऽपि शब्दः तथा न भवेत् तर्हि अनेन सूत्रेण कस्य प्रातिपदिकसंज्ञा स्यात् तस्मात् तादृशाः अपि शब्दाः सन्ति ये प्रत्ययान्त तदादि भिन्नाः सन्ति इत्युक्ते यत्र प्रकृति प्रत्यय विभागाः न सन्ति अव्युत्पन्नाः तेषां शब्दानाम् अनेन सूत्रेण प्रातिपदिकसंज्ञा विधीयते एवञ्च इति प्राचीनानां मतम् नाम इदं सूत्रम् अव्युत्पत्तिपक्षस्य ज्ञापकम् अस्ति अव्युत्पन्नान्येव अस्य सूत्रस्य उदाहरणानि इति प्राचीनानां मतं वर्तते अग्रे तच्चिन्त्यं हरदत्तः अस्ति पदमञ्जरीकारः पदमञ्जरी काशिकायाः व्याख्यानमस्ति न्यासः एवं पदमञ्जरी इति व्याख्यानद्वयम् तत्र हरदत्तेन किम् उक्तम् व्युत्पत्तिपक्षेपि निपातार्थम् अनुकरणार्थं च इदं सूत्रम् व्युत्पत्तिपक्षेपि निपातार्थम् अनुकरणार्थं निपातस्य इदानीं तैः किम् उच्यते निपातस्य प्रातिपदिकसंज्ञा अनेन सूत्रेण भवति निपाते चादि निपाताः सन्ति तेषां तत्र प्रकृति प्रत्यय भिन्नत्वं प्रत्ययान्त तदादि भिन्न एतत् सर्वं वर्तते धातु भिन्नत्वं चादीनां चादी निपाताः ये सन्ति ते धातु भिन्नाः प्रत्यय भिन्नाः प्रत्ययान्त तदादि भिन्नाः तर्हि तेषां प्रातिपदिकसंज्ञा सिद्ध्यर्थम् इदं सूत्रम् अपेक्षितम् एवञ्च अव्युत्पन्नान्येव उदाहरणानि इति न नाम व्युत्पत्तिपक्षे अपि चादीनां निपातानां प्रातिपदिकसंज्ञा सिद्ध्यर्थम् इदं सूत्रम् आवश्यकम् अस्ति एवं अनुकरणानाञ्च तत्र प्रकृतिप्रत्यय विभागो नास्ति अनुकरणविषये भुवः प्रभवः अथवा क्षयो दीर्घात् तत्र भुवो भुक् लुङ् लिटोः एतेषु सूत्रेषु भू इति अनुकरणं क्रियते अनुकरणं कृत्वा तस्य क्रियावाचकत्वं नास्ति अतः धातुत्वं नास्ति धातु भिन्नत्वं प्रत्यय भिन्नत्वं प्रत्ययान्त तदादि सर्वम् अस्ति तत्र अनुकरणं
तस्य प्रातिपदिकसंज्ञा सिद्ध्यर्थमपि इदं सूत्रम् अपेक्षितमस्ति। अवगतं वा? अव्युत्पन्नानि प्रातिपदिकान्येव उदाहरणानि इति न, निपातार्थम् अनुकरणार्थं च इदं सूत्रम् आवश्यकम् अस्ति। निपातानां प्रातिपदिकसंज्ञा विधानार्थम् एवं अनुकरणानां प्रातिपदिक नाम व्युत्पत्तिपक्षे अपि निपातानां तत्र प्रकृतिप्रत्यय विभागो नास्ति इति कृत्वा केवलम् एकः एव पक्षः अस्तु व्युत्पन्नानि प्रातिपदिकानि तत् स्वीक्रियते चेदपि निपातार्थम् अनुकरणार्थं च नाम निपातस्य प्रातिपदिकसंज्ञा विधानार्थम् अनुकरणानां च प्रातिपदिकसंज्ञा विधानार्थम् इदं सूत्रम् आवश्यकं भवति। अवगतम्? इति तत् तुच्छम् इति चिन्त्यं तत् चिन्त्यम् इति उच्यते। ग्रंथ अवगतो न वा? विषयः अवगतो न वा? कः विषयः? व्युत्पत्तिपक्षे अपि इदं सूत्रम् आवश्यकम् अस्ति। व्युत्पन्नान्येव प्रातिपदिकानि न अव्युत्पन्नानि। सर्वं नाम धातुजमाः इत्यादि निरुक्तवचनात् सर्वाणि प्रातिपदिकानि व्युत्पन्नान्येव इत्येव स्वीक्रियते। तथापि तर्हि तस्मिन् पक्षे इदानीं सर्वेषां व्युत्पन्नत्वे प्रत्ययान्ततदादिभिन्नत्वम् इति कुत्रापि न गच्छति चेत् अस्य सूत्रस्य कुत्र प्रवृत्तिः स्यात् इति चेत् निपातानां प्रातिपदिकसंज्ञार्थम् अनुकरणानां प्रातिपदिकसंज्ञार्थम् इदं सूत्रम् आवश्यकमस्ति। अवगतम्? धातुत्वम् अतिदिश्यतां न। धातुत्वं नाम इदानीं क्रियावाचकत्वं यत्र वर्तते तस्यैव धातुत्वं। क्रियावाचकस्यैव धातुसंज्ञा भवति। तत्र धातुत्वम् आगच्छति चेत् तत्र इदानीं गवित्ययमाह इत्यादिषु अनुकरणेषु स्वीक्रियताम्। तत्र गव इति अनुकरणं, गव इति अयमाह इत्यत्र तत्र गव इत्यस्य प्रातिपदिकसंज्ञा सिद्ध्यर्थं तदर्थम् इदं सूत्रम् अपेक्षितं भवति। यदि तत्र धातुत्वम् आनीयते तर्हि तत्र धातुभिन्नत्वं नास्ति इति कृत्वा तस्य प्रातिपदिकसंज्ञा न स्यात् इति उच्यते चेत् गवित्ययमाह इत्यत्र वान्तं यद् अनुकरणमस्ति तस्य प्रातिपदिकसंज्ञा सिद्ध्यर्थम् इदं सूत्रम् अपेक्षितम्। भुवा इत्यादिषु इदानीं किमस्ति तत्र अनुकरणं यत्र भवति तत्र विवक्षाद्वयमस्ति। तत्र भेदविवक्षा इति एकः पक्षः, अभेदविवक्षा इति अपरः पक्षः। तत्र भेदविवक्षा पक्षे अनुकार्यनिरूपितशक्तिमत्वम् अनुकरणे भवति। अनुकार्यनिरूपितशक्तिमत्वं भवति तत्र अनुकरणे। किन्तु तस्य इदानीं किमस्ति, भुवा इत्यत्र भू इति यद् वर्तते तद् अनुकरणं। यदि भेदविवक्षा स्वीक्रियते, भेदविवक्षा पक्षे अनुकार्यभूतः यः भू नाम क्रियावाचकः यः धातुसंज्ञकः भू अस्ति तन्निरूपिता शक्तिः नाम भू इति या अनुपूर्वी वर्तते तादृश अनुपूर्वी निरूपिता शक्ति तत्र भू इति अनुकरणे वर्तते। शक्तिः अस्ति इति कृत्वा तत्र अर्थवत्वमस्ति। इदानीं सः भू यः वर्तते सः न क्रियावाचकः। क्रियावाचकः यः भू तस्य या अनुपूर्वी वर्तते तद्बोधकत्वमेव तत्र वर्तते, न तु क्रियावाचकत्वमस्ति। अतः तस्य
धातुत्वं नास्ति, धातुत्वं नास्ति, तर्हि तत्र धातुभिन्नत्वं प्रत्ययभिन्नत्वं प्रत्ययान्तदादिभिन्नत्वम् एतत् सर्वम् अस्ति इति कृत्वा तस्य प्रातिपदिकसंज्ञा भवति। प्रातिपदिकसंज्ञायां सत्यां विभक्तयः उत्पद्यन्ते, भुवः इत्यादि निर्देशः भिन्नः इति पक्षः। अभेदविवक्षा पक्षे किं भवति? अभेदविवक्षा पक्षे इदं यद् अनुकरणम् अस्ति तद् अनुकरणं अनुकार्य सदृशम् अस्ति। सादृश्यं तत्र आनुपूर्व्योः सादृश्यम् अस्ति। अनुकार्यस्य या आनुपूर्वी सैव आनुपूर्वी अनुकरणस्य अस्ति। इदं यत् सादृश्यं तादृशसादृश्येनैव अस्य अनुकरणस्य अनुकार्यबोधकत्वं वर्तते। सादृश्यम् अस्ति इति कृत्वा इदम् अनुकरणम् अनुकार्यं बोधयति। अस्यां स्थितौ अस्मिन् अनुकरणे शक्तिः नास्ति, वृत्तिमत्वं नास्ति, वृत्तिमत्वं नास्ति अत्र अनुकरणे। एवं रीत्या कश्चित् भेदः अस्ति। अनुकरण तत्र अभेदविवक्षा एवं भेदविवक्षा इति भेदः। किन्तु भेदविवक्षायामेव यतोहि वृत्तिमत्वं तु अपेक्षितं, वृत्तिमत्वम् अपेक्षितम्, अर्थवत्वम् अपेक्षितम्, अर्थवत्वम् अपेक्षितमस्ति। अतः तस्मिन् पक्षे अर्थवत्वं भवति, तत्र धातुभिन्नत्वादिकं वर्तते। तत्र धातुसंज्ञा तस्य न भवति अनुकरणस्य। प्रकृतिवद् अनुकरणं भवति इति न्यायेनापि परिभाषयापि अनुकरणस्य धातुसंज्ञा नास्ति। तत्र अनुकरणं शक्त्या अनुकार्यं बोधयति, न तु क्रियां बोधयति। क्रियाबोधकत्वं नास्ति इति कृत्वा तस्य धातुसंज्ञा न भवति। धातुभिन्नत्वमस्ति, धातुभिन्नत्वमेव तत्र वर्तते इति कृत्वा इदानीम् अनुकरणानां प्रातिपदिकसंज्ञाविधानार्थम् इदं सूत्रं व्युत्पत्तिपक्षेऽपि आवश्यकं भवति। तर्हि अव्युत्पत्तिपक्षस्य ज्ञापकम् इति तथा वक्तुं न शक्यते। व्युत्पत्तिपक्षेऽपि अस्य सूत्रस्य आवश्यकता अस्ति। अव्युत्पन्नान्येव उदाहरणानि इति न, व्युत्पत्तिपक्षेऽपि निपातानि अनुकरणानि अस्य सूत्रस्य उदाहरणानि भवन्ति इति तेषां मतं। किन्तु तत् चिन्त्यं, चिन्त्यं कथं चिन्त्यं? तत्र चिन्ता का कर्तव्या, विचारः कर्तव्यः। तत्र कः विचारः कर्तव्यः? तत्र व्युत्पत्तिपक्षे यदि सर्वाणि अपि प्रातिपदिकानि व्युत्पन्नानि इति यदि पक्षः अस्ति तर्हि च इत्यपि व्युत्पन्नं भवितुमर्हति, वा इत्यपि व्युत्पन्नं भवितुमर्हति। कश्चन धातुः, कश्चन प्रत्ययः तत्रापि कल्पयितुं शक्यते। गुणादिप्रत्ययाः बहुविधाः वर्तन्ते एव, तादृशः कश्चन प्रत्ययः अत्रापि भवितुमर्हति, कश्चित् धातुः भवितुमर्हति। तर्हि अत्रापि धातु प्रत्यय कल्पना भवितुमर्हति, अस्यापि व्युत्पन्नत्वं सम्भवति। एवञ्च निपातानां व्युत्पत्तिपक्षः इत्येव स्वीक्रियते चेत् निपातानाम् अनुकरणानां सर्वेषामपि काचित् व्युत्पत्तिः, कश्चन प्रतिपत्तेर्विभागः अस्माभिः कल्पयितुं शक्यते। तर्हि तस्यां स्थितौ इदम् उदाहरणं न भवितुमर्हति। तदेव तच्चिन्त्यम् उच्यतामग्रे। तत्रापि प्रकृत्यादिकल्पना संभवात्, तत्रापि संभवति, प्रकृत्यादीनां कल्पना तत्रापि संभवति। निपात विषये, अनुकरण विषये च प्रकृत्यादि। अग्रे वस्तुतस्तु व्युत्पत्तिपक्षेऽपि बहुपटवः इत्याद्यर्थं सूत्रम्। वस्तुतस्तु एतेषाम् इदानीं मतं वर्तते। व्युत्पत्तिपक्षे बहुपटवः, बहुपटवः इत्याद्यर्थं सूत्रमस्ति। बहुपटवः, बहुपटु, बहुपटु इत्युक्ते ईषदूनः पटवः, न तु अधिकाः पटवः इति न, बहुपटवः न्यूनः। ईषदु
विभाषा बहुच पुरस्तात्तु इति सूत्रम्। विभाषा बहुच पुरस्तात्तु अत्र किं भवति बहुच इति प्रत्ययः तद्धित प्रत्ययः। प्रत्ययः सामान्यतः प्रकृतेः अनन्तरं भवति खलु, प्रत्ययः परः भवति, किन्तु अयं प्रत्ययः पुरस्तात् पूर्वं भवति। अयं प्रत्ययः पूर्वं भवति तर्हि किं वदति पटु जस् इति प्रकृतिः अस्य प्रत्ययस्य। पटु जस् इति अस्य प्रत्ययस्य प्रकृति सुबन्तात् तद्धितः भवति, सुबन्तात् तद्धितोत्पत्तिः इति सिद्धान्तः। तर्हि पटु जस् इति सुबन्तमस्ति। इदानीं बहुच इति प्रत्ययः भवति कुत्र भवति, आदौ भवति, तर्हि बहु पटु जस् इति भवति। इदानीम् अयं यः समुदायः वर्तते सा कीदृशः समुदायः अस्ति। इदानीं धातु भिन्नः अस्ति, प्रत्यय भिन्नः अस्ति, प्रत्ययान्त तदादि भिन्नः अस्ति न वा, अस्ति। कुतः जस् नास्ति वा प्रत्ययः, अस्मिन् समुदाये जस् इति प्रत्ययः नास्ति वा, प्रकृति प्रत्ययः नास्ति सा। जस् प्रत्ययः कस्मात् विहितः, पटु शब्दात् विहितः, न तु बहु पटु शब्दात् विहितः। अतः जस् प्रत्ययमादाय प्रत्ययान्त तदादित्वम् इति वक्तुं न शक्यते। पटु जस् इत्यस्यैव प्रत्ययान्त तदादित्वम्, न तु बहु पटु जस् इत्यस्य। तर्हि प्रत्ययान्त तदादि भिन्नः अर्थवान् अपि अस्ति। उत्तरसूत्रेण तु अस्य प्रातिपदिक संज्ञा भवति वा, कुतः तद्धितान्त तदादित्वं नास्ति। अत्र तद्धितान्त तदादित्वं नास्ति, तद्धित संज्ञकः प्रत्ययः अन्ते नास्ति, अत्र पूर्वमस्ति। अतः तद्धितान्त तदादित्वाद् अस्य प्रातिपदिक संज्ञा इति वक्तुं न शक्यते। पूर्वसूत्रेणैव अस्य प्रातिपदिक संज्ञा भवति। एवमेव शिवभागवतः परमगार्ग्यायनः इत्यादीनामपि अनेन सूत्रेण पूर्वसूत्रेणैव प्रातिपदिक संज्ञा भवति। बहु पटु जस् इति तस्य धातु भिन्नत्वात् प्रत्यय भिन्नत्वात् प्रत्यांत तदादि भिन्नत्वात् अर्थवत्वात् च अर्थवत् धातुर प्रत्यय प्रातिपदिकम् इति सूत्रेण प्रातिपदिक संज्ञार्थम् इदं सूत्रं व्युत्पत्ति पक्षेपि आवश्यकमस्ति। अव्युत्पत्ति पक्षे एव न, यत्र प्रकृति प्रत्यय विभाग ज्ञान पूर्वकं शास्त्र प्रवृत्तिः भवति तत्रापि प्रातिपदिक संज्ञा विधानार्थम् अस्य सूत्रस्य आवश्यकता वर्तते, न तु केवलानाम् अभ्युत्पन्नानाम् एव कृते अस्य सूत्रस्य आवश्यकता अस्ति। व्युत्पत्ति पक्षेपि बहुपटवः इत्याद्यर्थमिदं सूत्रं। वस्तुतस्तु अग्रे न चैवं बहुच पूर्वः इत्येव सूत्रत्याम् इति वाच्यम्। तर्हि तत्र शङ्का कर्तुः आशयः कः अस्ति, केवलं बहुपटवः इत्याद्यर्थमेव एतदर्थमेव सूत्रम् अस्ति चेत् अर्थवदधातुरप्रत्यये एतावत् सूत्रं किमर्थं, बहुच पूर्वं प्रातिपदिकम् अथवा बहुच पूर्वः प्रातिपदिकम् इत्येव सूत्रेताम्। अस्यैव यदि प्रातिपदिक संज्ञा अस्य सूत्रस्य प्रयोजनमस्ति तर्हि बहुच पूर्वं प्रातिपदिकम् इत्येव सूत्रेताम्। अस्य प्रातिपदिक संज्ञा अनेनैव सूत्रेण भविष्यति। न चैवं बहुच पूर्वम् इत्येव सूत्रेताम् इति वाच्यम्। मूलकेनोपदंसम् इत्यादौ कृदन्तत्वेनाति प्रसंगात्। तर्हि उच्यते अतिप्रसंगः भवति। यदि बहुच पूर्वं प्रातिपदिकम् इत्येव सूत्र्यते तथा सति मूलकेन उपदंशम् इति एकः प्रयोगः। उपदंशस्तृतीयायाम् इति सूत्रेण
तृतीयांते उपपदे उपसर्ग पूर्वक दंश धातोः णमुल् प्रत्ययः भवति। मूलकेन उपदंशम् इति प्रयोगः तत्र वर्तते। अनन्तरं तृतीया प्रभृति न्यन्यतरस्याम् इति सूत्रेण विकल्पेन मूलकेन इत्यस्य उपदंशम् इत्यनेन उपपदसमासः विकल्पेन भवति। तर्हि मूलकेनोपदंशम् इति एकः वाक्यं यस्मिन् पक्षे वाक्यं भवति मूलकेनोपदंशम्, समासः भवति चेत् मूलकोपदंशम् इति प्रयोगद्वयमस्ति। मूलकोपदंशम् मूलकेनोपदंशम्। अत्र मूलकेन उपदंशम् अत्र वाक्यं यद्वर्तते अस्य वाक्यस्य कृदन्ततदादित्वात् प्रातिपदिकत्वापत्तिः। कथं कृदन्ततदादित्वम्? उत्तरसूत्रे कृदन्ततदादेः प्रातिपदिकसंज्ञा विधीयते खलु, उत्तरसूत्रेण विधीयते। तत्र एका परिभाषा अस्ति, कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् इति परिभाषा श्रुता। नख निर्भिन्नः, नखैर्भिन्नः इत्यपि नख भिन्नः, नखैर्निर्भिन्नः नख निर्भिन्नः इत्यपि भवति। तत्र कौमुद्याम् इयं परिभाषा उक्ता, कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणं। तत्र गतिपूर्वकस्य ग्रहणमस्ति। तद्वत् नाम कृदन्ततदादेः यत्र ग्रहणं भवति, यथा तत्र कर्तृकरणे कृता इति वर्तते। कृता इत्युक्ते कृदन्ततदादिना इत्यर्थः। कृता बहुलम् इति अस्ति, कर्तृकरणे कृता बहुलम्। कृत्पदेन कृदन्ततदादेः ग्रहणं भवति तत्र। तर्हि कृदन्ततदादेः यत्र ग्रहणमस्ति, कृद्ग्रहणं नाम कृदन्ततदादेः ग्रहणं। कृदन्ततदादेः ग्रहणे गतिपूर्वकस्य कृदन्ततदादेः कारकपूर्वकस्य च कृदन्ततदादेः तेन ग्रहणं भवति। नाम किं? गतिपूर्वके कृदन्ततदादौ कृदन्ततदादित्वम् अतिदिश्यते अनया परिभाषया। कारकपूर्वक कृदन्ततदादौ अपि कृदन्ततदादित्वम् अतिदिश्यते। यथा निर्भिन्नम् इत्यत्र वस्तुतः कृदन्ततदादित्वं भिन्नम् इत्यत्र अस्ति, भिन्न इत्यत्रैव अस्ति कृदन्ततदादित्वं। किन्तु कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् इति परिभाषया किं क्रियते? निर्भिन्न इति गतिपूर्वके कृदन्ततदादौ कृदन्ततदादित्वम् अतिदिश्यते। एवञ्च इदानीं निर्भिन्न इत्यपि कृदन्ततदादि भवति परिभाषया। एवञ्च कर्तृकरणे कृता बहुलम् इत्यत्र कृत्पदेन निर्भिन्न इत्यस्य समुदायस्य गतिपूर्वकस्यापि ग्रहणं भवति। तृतीयान्तेन सह समासः भवति, नख निर्भिन्न। तद्वदत्रापि कृदन्ततदादेः प्रातिपदिकसंज्ञा क्रियते। तर्हि कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् एवञ्च कारकपूर्वस्यापि ग्रहणं भविष्यति। तर्हि मूलकेनोपदंशम्, अत्र वस्तुतः उपदंशम् इत्येव उपदंशम् इति अस्ति। उपदंशम् इत्येव कृदन्ततदादि वर्तते, णमुल् प्रत्ययः। उपदंशम् इत्येव कृदन्ततदादि वर्तते। किन्तु कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् इति परिभाषया मूलकेन इति करणकारकं तृतीया वर्तते खलु, करणकारकमस्ति तत्। भुङ्क्ते इत्यत्र करणमस्ति मूलकेन। मूलकेन उपदंशं भुङ्क्ते इति वाक्यमस्ति। तर्हि तत्र मूलकेन इति तृतीयान्तमस्ति, करणं वर्तते, तर्हि कारकं वर्तते तत्। तर्हि कारकपूर्वके अर्थात् मूलकेनोपदंशम् इत्यत्रापि कृदन्ततदादित्वम् अनया परिभाषया अतिदिश्यते। तथा च मूलकेनोपदंशम् इति समुदायस्य कृदन्ततदादित्वात् कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकत्वापत्तिः स्यात्। उपदंशम् वक्तुं शक्यते। वस्तुतः तत्र कृदन्ततदादित्वम् उपदंशम् इत्यत्र वर्तते, न तु केवलं दंशम्। दश धातोः एवं णमुल् प्रत्यय इति न कृदन्ततद, उपपूर्वक दश धातोः एव णमुल् प्रत्ययः। तर्हि उपदंशम् इति कृदन्ततद। तर्हि अत्र कृद्ग्रहणमस्ति, कृत्तद्धितसमासाश्च इत्यत्र।
तर्हि कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणं, तर्हि कारकपूर्वस्यापि ग्रहणं भविष्यति। तर्हि मूलकेनोपदंश इत्यस्य ग्रहणं भविष्यति। तर्हि अस्यापि कृदन्त तदादित्वं, तर्हि अस्यापि प्रातिपदिकत्वं स्यात्। प्रातिपदिकत्वे सुपो लुगापत्तिः, मूलकेन इत्यत्र सुपः लुक् स्यात्। अन्येपि दोषाः सन्ति। ग्रंथ टीका ग्रंथे विचारः भविष्यति। इदानीं मूलं समापयतु। न च समासग्रहणं नियमार्थमिति निस्तारः। इदानीं किम् उच्यते तत्र एका शङ्का, नाम इदानीं बहुच् पूर्वं प्रातिपदिकम् अथवा बहुच् पूर्वः प्रातिपदिकम् इति यदि सूत्र्यते चेत् दोषः अयमस्ति। कः? मूलकेनोपदंशम् इत्यस्य कृदन्त तदादित्वात् प्रातिपदिकत्वं स्यात् इति दोषः। तर्हि उच्यते तत्र एवं चेत् समासग्रहणं नियमार्थम् अस्ति। कृत्तद्धित समासाश्च इति सूत्रे समासग्रहणं नियमार्थमस्ति। यत्र संघाते पूर्वो भागः पदं तस्य चेत् भवति तर्हि समासस्यैव इति नियमः क्रियते। अस्मिन् संघाते मूलकेन उपदंशम् इति संघाते पूर्वो भागः पदमस्ति, मूलकेन इति भागः पदमस्ति। तर्हि तादृश संघातस्य मूलकेन उपदंशम् इति संघातस्य प्रातिपदिक संज्ञा भवति चेत् तर्हि समासस्यैव भवति, तेन वाक्यस्य न। इदं तु वाक्यमस्ति, अयं तु न समासः, वाक्यं खलु इदं। तर्हि वाक्यस्य तु व्यावृत्ति समासग्रहणकृत नियमेन भवत्येव। तर्हि इयम् आपत्तिः वक्तुं न शक्यते खलु। तर्हि उच्यते अयं अस्य समासग्रहणस्य नियमार्थत्वं कदा सिद्ध्यति? यदा अर्थवत् अधातुः अप्रत्ययः प्रातिपदिकम् इति सूत्रं भवति तदा एव। न तु बहुच् पूर्वं प्रातिपदिकम् इति सूत्रमस्ति चेत् समासग्रहणस्य नियमार्थत्वं न सम्भवति। अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रसत्त्वे एव समासग्रहणस्य नियमार्थत्वं सिद्ध्यति। कथं? समासग्रहणम् इदानीं किं समासस्य संज्ञा विधानार्थमस्ति। राजन्नस्पुरुषु इत्यस्य प्रातिपदिक संज्ञा विधानार्थं खलु समासग्रहणं कृतं। राजन्नस्पुरुषु इत्यस्य तु प्रातिपदिक संज्ञा अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रेणैव सिद्धमस्ति। यतोहि राजन्नस्पुरुषु इति समुदायः धातु भिन्नः, प्रत्यय भिन्नः, प्रत्ययान्त तदादि भिन्नः अपि अस्ति। अयं समुदायः प्रत्ययान्त तदादिः अस्ति वा? राजन् गस् पुरुष सु इति समुदायः प्रत्ययान्त तदादिः अस्ति। राजन् गस् पुरुष सु इति समुदायः प्रत्ययान्त तदादिः अस्ति? नास्ति। राजन् गस् इति समुदायः प्रत्ययान्त तदादिः अस्ति। पुरुष सु इति समुदायः प्रत्ययान्त तदादिः अस्ति। किन्तु राजन् गस् पुरुष सु इति समुदायः प्रत्ययान्त तदादिः नास्ति। तर्हि प्रत्ययान्त तदादि भिन्नत्वमपि अस्ति। तर्हि पूर्वसूत्रेणैव प्रातिपदिकत्वं सिद्धम्। अतः सिद्धे सति आरभ्यमाणो विधिर् इति न्यायेन समासग्रहणं नियमार्थं भवति। उत्तरसूत्रे समासग्रहणं नियमार्थं भवति। तथा च नियमं करोति यत्र संघाते पूर्वो भागः पदं तस्य चेत् भवति तर्हि समासस्यैव इत्यादि नितेन वाक्यस्य व्यावृत्तिः क्रियते। किन्तु बहुच् पूर्वं प्रातिपदिकम् इति सूत्रं यदि भवति अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इत्यस्य स्थाने, तर्हि किं समासग्रहणस्य नियमार्थत्वं सम्भवति वा? सम्भवति। तर्हि नियमेन व्यावृत्तिः भवितुमर्हति मूलकेन उपदंशम् इत्यस्य। अर्थवदधातुरप्रत्यय इति सूत्रसत्त्वे एव मूलकेनोपदंशम् इत्यस्य परत्वात् समासग्रहणकृत नियमेन व्यावृत्तिः भवति। कृदन्त तदादित्वेन तस्य कृत् ग्रहणेन प्रातिपदिक संज्ञा प्राप्नोति। समासग्रहणेन प्रातिपदिक संज्ञायाः वारणं प्राप्नोति, निवृत्ति। तर्हि कृदन्त तदादित्वेन प्रातिपदिकत्वं स्याद्वा समासग्रहणकृत नियमेन तस्य प्रातिपदिकत्व व्यावृत्ति स्याद्वा
इति विचिकित्सायां तत्र परत्वात् एकस्मिन्नेव सूत्रे कृत् तद्धित समासाश्च इति सूत्रेव परं वर्तते समासः। परत्वात् समास ग्रहण कृत नियमेन व्यावृत्तिरेव भवति अस्य प्रातिपदिकत्वस्य। कृत् तद्धित समासाश्च इति सूत्रे कृत् तद्धित समास इति वर्तते खलु। क्रमेण पूर्वं किम् अस्ति? कृत् अनन्तरं तद्धित अनन्तरं समास। इदानीं कृत् इति वर्तते, कृत् पदेन कृदन्त तदादेः ग्रहणं। तर्हि कृत् ग्रहणे गतिकारक पूर्वस्यापि ग्रहणं। तर्हि मूलकेन उपदंशम् इत्यत्र प्रातिपदिकत्वं कृत् ग्रहणेन प्रातिपदिकत्वम् अस्य प्राप्तं न वा? प्राप्तम्। एवं समास ग्रहणमस्ति, समास ग्रहणकृत नियमेन अस्य प्रातिपदिकत्वस्य व्यावृत्तिः निषेधः प्राप्तः। तर्हि किं स्यात्? प्रातिपदिक संज्ञा स्यात् वा समास ग्रहणकृत नियमेन व्यावृत्ति स्यात् वा इति चेत् परत्वात्। अन्यत्र लब्धावकाशत्वम् अस्त्येव उभयोः, कृतग्रहणस्य समासग्रहणस्य च अन्यत्र लब्धावकाशत्वं वक्तुं शक्यते। तर्हि इदानीं युगपत् उभयोः प्राप्तिः अस्ति। तर्हि परत्वात् मूले आगच्छति। भवद्भिः कृत्तद्धित समासाश्च इति यदा पठिष्यते तत्र सर्वम् आगच्छति, अयं विषयः आगच्छति। अस्तु। अर्थवत् सूत्रारब्धं विना समासग्रहणस्य नियमार्थत्वायोगादिति समासग्रहणस्य नियमार्थत्वमेव न सम्भवति अर्थवत् सूत्रारम्भं विना। तथा च व्यावृत्तिः भवितुं नार्हति। मूलकेन उपदंशम् इत्यस्य प्रातिपदिकत्वापत्तिः दुर्वारा स्यात्। तस्मात् एवं वक्तुं न, बहुत पूर्वं प्रातिपदिकम् इति न्यासः कर्तुं न शक्यते। तद्धित समासाश्च अर्थवत् इत्यानुवर्तते। इदं सूत्रान्तरमस्ति। इदम् अन्यैः आचार्यैः पाठयिष्यते, मया न पाठनीयं। मया इदानीं शब्दरत्नग्रन्थः पाठनीयः अस्ति। इदानीम् आरम्भे पुनः आगच्छति।